धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः दण्डो दमयिता दमः दण्डो दमयिता दमः अपराजितः सर्वसहो अपराजितः सर्वसहो अपराजितः सर्वसहो नियन्ता नियमो यमः नियन्ता नियमो यमः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्त्ववान् सात्विकः सत्यः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः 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 अभिप्रायः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः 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 विहाय स गतिर्ज्योतिस् विहाय स गतिर्ज्योतिस् विहाय स गतिर्ज्योतिस् सुरुचिर्हुतभुक् विभुः सुरुचिर्हुतभुक् विभुः सुरुचिर्हुतभुक् विभुः रविर्विरोचनः सूर्यस् रविर्विरोचनः सूर्यस् रविर्विरोचनः सूर्यस् सविता रविलोचनः सविता रविलोचनः सविता रविलोचनः अनन्तो हुतभुग् वियुजि हुतभुग् भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः अनन्तो हुतभुग् वियुजि हुतभुग् भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः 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 कपिलः कपिलव्ययः कपिलः कपिलव्ययः कपिलः कपिलव्ययः स्वस्ति कृत् स्वस्ति स्वस्ति कृत् स्वस्ति स्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः स्वस्ति भुक् स्वस्ति दक्षिणः स्वस्ति भुक् स्वस्ति अरौद्रः कुण्डली चक्री अरौद्रः कुण्डली चक्री अरौद्रः कुण्डली चक्री विक्रम्यूर्जित शासनः विक्रम्योर्जित शासनः विक्रम्योर्जित शासनः शब्दातिगः शब्दसहः शब्दातिगः शब्दसहः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो अक्रूरः पेशलो दक्षो अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः दक्षिणः क्षमिणाम्बरः दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः विद्वत्तमो वीतभयः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः
वीरः रक्षणः सन्तो वीरः रक्षणः सन्तो वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर् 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 जितमन्युर्भयापहः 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 चतुरश्रो गभीरात्मा चतुरश्रो गभीरात्मा चतुरश्रो गभीरात्मा विदिशो व्याधिशो दिशः विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीस् अनादिर्भूर्भुवो लक्ष्मीस् अनादिर्भूर्भुवो लक्ष्मीस् सुवीरो रुचिराङ्गदः सुवीरो रुचिराङ्गदः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर् जननो जनजन्मादिर् जननो जनजन्मादिर् भीमो भीमपराक्रमः भीमो भीमपराक्रमः भीमो आधारनिलयो धाता आधारनिलयो धाता आधारनिलयो धाता पुष्पहासः प्रजागरः पुष्पहासः प्रजागरः पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः ऊर्ध्वगः सत्पथाचारः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्रमाणं प्राणनिलयः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः प्राणभृत् प्राणजीवनः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा तत्त्वं तत्त्वविदेकात्मा तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारस् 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 सविता प्रपितामहः सविता प्रपितामहः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञाङ्गो यज्ञवा यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञभोग्यज्ञसाधनः यज्ञभोग्यज्ञसाधनः यज्ञान्तकृद् यज्ञगुह्यम् यज्ञान्तकृद्यज्ञगुह्यम् यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नादयेव च अन्नमन्नादयेव च आत्मयोनिस्वयं जातो आत्मयोनिस्वयं जातो आत्मयोनिस्वयं जातो वैखानः सामगायनः वैखानः सामगायनः वैखानः सामगायनः देवकी नन्दनः स्रष्टा देवकी नन्दन स्रष्टा देवकी नन्दन स्रष्टा क्षितीशः पापनाशनः क्षितीश शङ्खभृन्नन्दकी चक्री शङ्खभृन्नन्दकी चक्री शङ्खभृन्नन्दकी चक्री
शार्ङ्गधन्वा गदाधरः शार्ङ्गधन्वा गदाधरः शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यस् रथाङ्गपाणिरक्षोभ्यस् सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति सर्वप्रहरणायुध ॐ नम इति सर्वप्रहरणायुध ॐ नम इति वनमाली गदीशार्ङ्गी वनमाली गदीशार्ङ्गी वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी शङ्खी चक्री च नन्दकी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो ॐ शुक्लाम्बरधरं विष्णुं शुक्लाम्बरधरं विष्णुं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं शशिवर्णं चतुर्भुजं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् प्रसन्नवदनं ध्यायेत् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयद्विरदवक्त्राद्या यस्य द्विरदवक्त्राद्या यस्य द्विरदवक्त्राद्या पारिषद्याः परशतम् पारिषद्याः परशतम् पारिषद्याः परशतम् विघ्नं निघ्नन्ति सततम् विघ्नं निघ्नन्ति सततम् विघ्नं निघ्नन्ति सततम् विश्वक्सेनं तमाश्रये विश्वक्सेनम् व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम्